तस्य तावदपि जीवभावः भवति, किन्तु तदत्र श्रुत्या तद्विषया श्रुतिः यत्र न विद्यते। मतान्तरे ज्ञानात् जीवस्यापि उपास्यत्वम् उपासकेन अहङ्ग्रहोपासनया ऐक्यं यद्यपि सिद्ध्यति, तथापि तादृश तुतेरभावात्, श्रवणाभावात्, जीवस्य आहत्य उपास्यत्वेन श्रवणाभावात् तत्र एकस्मिन्नेव जीवे उपास्य उपासकभावः तत्र न भवति। तेषाम् उपासकपुरुषौ तु पठितुं भवता। तथा च सति उपास्य गुणान्वयात् पठ्यतां पंडित जी। जी। सत्य संकल्पत्वेति सत्य संकल्पत्वं वितथ संकल्पत्वं न तो सिद्ध विषय संकल्पराहित्यं श्रुत्यंतर प्रसिद्ध हेय गुणत्व सिद्ध्याद्यनुसारेणैक पदस्योचितत्वात् तच्च स्वाभाविकं नित्याविर्भूतं ब्राह्ममेव ग्राह्यं न तो मुक्तौ हेत्वन्तराधीनाविर्भावम् हेत्वाक्षेपकल्पना गौरवात् सर्वकर्मत्वं सर्वप्रपञ्चरूपकार्यत्वं कर्मशब्दस्य बालाक्यधिकरणन्यायेन कार्यमात्रपरत्वात् सर्वकामत्वं सर्वकामयत इति व्युत्पत्त्या सकलसिद्ध्यविषयकामनावत्वं सर्वकल्पानुयायी सकलभोग्यवास्तुशालित्वं वा एतेन सर्वगन्धः सर्वरस इति व्याख्यातम्। सर्वम् इदम् अभ्यातम् इति उपासना कालवृत्ति सकल प्रपंच व्यापित्वं तत्कालिकं न तु उपासकस्य मुक्तिकाले भविष्यत् तात्कालिक प्रपंच व्यापित्वम्। सर्वमिदम् अभ्यात इति उपासना कार्यवृत्तिः सकल प्रपंच व्यापित्वं तात्कालिकं न तु उपासकस्य मुक्तिकाले भविष्य तात्कालिक प्रपंच व्यापित। अतो सर्वमिदम् अभिव्याप्तं पूर्वमेव अभ्यातं पूर्वमेव व्याप्तं भवति, अतएव तत् उपासनाया अनन्तरं सर्वं सार्वत्म्यं भविष्यति, इदानीं नास्ति इति प्रसङ्गः अत्र न स्वीकृतम्। अवाकित्वम् उपासना काले इंद्रियोपलक्षित सकलेन्द्रियराहित्यम् अथवा यस्य अर्थः स्पष्टं न भवति। अवाक्यत्वम् इत्यस्य को अर्थः? वाक्य शब्द अवाकित्वम ये अवाक वाग इंद्रिय उपलक्षित सकल इंद्रिय राहित्यम अवाकित्वम वाग वाक वाकित्वम उपासना काले वागेन्द्रियोपलक्षित सकल इंद्रिय राहित्यम वाकी शब्दो वागवाचिनो वाक शब्दादि शब्दात् इनि प्रत्ययस्य तदस्य अस्ति इति वर्तमाने विहितत्वात् वाकी
अच्छा, अग्रे पठ्यतां वाक्ये। अतः सत्यसङ्कल्पत्वादिकं अतः सत्यसङ्कल्पत्वादिकं ब्रह्मणि एव उपपद्यते न जीव इत्यर्थः। ननु अत्रैव प्रकरणे तत्क्रतुन्यायप्रतिपादनात् तदनुसारेण ये गुणा मुक्तौ उपासकेन प्राप्तुं शक्यः तत्परत्वेनैव सत्यसङ्कल्पादिशब्दाः व्याख्यातव्याः, न तु ब्रह्मसाधारणगुणपरत्वेन इति चेत् न तत्क्रतुन्यायस्य जगद्व्यापारवर्जाधिकरणानुसारेण ब्रह्मासाधारणगुणातिरिक्तगुणविषयत्वात्। अन्यथा एष सर्वेश्वरः, एष भूतपालः, एष भूतपतिः, एष सेतुर्विधारण, येषां लोकानां संभेदाय संभेदाये संभेदाय इत्यादि वाक्यैः तासु तासु विद्यासु प्रपञ्चितानां सर्वेश्वरत्व, सर्वधारत्व, सर्वकारणत्वादिगुणानां न- अ, अनुशास अनुशास्यत्व प्रसंगात ब्रह्मणि उपासना कालेपि आविर्भावगतः सत्यसंकल्पत्वादीनां उपासनकालेऽपि उपा आविर्भावतः सत्यसङ्कल्पत्वादीन् उपासीनस्य मुक्तिकाले ध्वनि दृश्यते। जी सत्यसङ्कल्पत्वस्य सत्यसङ्कल्पत्वादीनाम् उपासीनस्य मुक्तिकारे तदाविर्भावसत्ता मात्रेण तत्क्रतुज्ञाय प्रवृत्तिमुपस्थेश्च। ये तत्क्रतुन्यायः अवलोकितं कोशे तत्क्रतुन्यायः किं भवति? तत्क्रतुन्यायः स्वामीचरणाः न्यायः संकल्पानुसारमेव फलम् इति कृत्वा किमपि आसीत्। है संकल्पानुसारमेव यत् फलं भवति तत्क्रतुन्यायः एवं स्वामीचरणः। तत्क्रतुः तस्मात् क्रतुं कुर्वीत तस्मात् क्रतुं कुर्वीत इह लोके यत् क्रतुर्भवति प्रेत्य लोकान्तरेऽपि तत्क्रतुर्भवति इति उपनिषद्वाक्यं वर्तते। अस्यैव नाम तत्क्रतुन्यायः, अन्यत् किमपि वा। इदमेव स्यात् आचार्य, यो यत् सङ्कल्पः तत्सादृशेन सङ्कल्पेन अन्यत्रापि तादृशरूपेणैव विभावते इति कृत्वा तत्क्रतुन्यायः। तस्यैतः प्रीत्यो इत्येव अग्रे वर्तते। तथा इतः स अत्र यत् क्रतुर्भवति, इह यत् क्रतुर्भवति, तथा इतः प्रीत्य भवति इति श्रूयते। नहि खलु खलु इदानीं वयं तथा यथाभूतगुणः तथाभूतगुणोऽस्य शुश्रो भविता इति व्यवहारकाले पितृगुणानां पुत्रगुणानां च वर्तमानत्वभविष्यत्ववैषम्ये सति यथा तथा इति साम्यक्तिपादनं च दृश्यते। अत्र अस्य अर्थान्तरोः अपि अर्थान्तरोहे स यत् क्रतुर्भवति तथेतः प्रीत्य भवति इति न खलु इदानीम् अयं यथा भूतगुणः तथा भूतगुणस्य पुत्रो भविता इति व्यवहारकाले पितृगुणानां पुत्रगुणानां च वर्तमानत्व भविष्यत्ववैषम्ये सति अपि अत्र वयोः तत्र विषमदेशे स्थितिः विषमकाले स्थितिर्वर्तते सत्यपि यथा तथा इति साम्यक्तिपादनं च दृश्यते। तो यहापि एवं यथा यत् क्रतुर्भवति तथेतः प्रेत्य भवति इत्यत्रापि एवमेव ऊहनीयम्। तद्वत् अत्र नास्ति। अपि च अहङ्ग्रहवतीषु ब्रह्मोपासनासु अहमर्धो जीवो भाविना अर्चिरादि गतिमत्व सत्यसङ्कल्पत्वादिना उपादनीय इति तद्विषयत्वेनापि तत्क्रतुन्याय उपपद्यते। अग्रे पठ्यतां पंडितजी। वस्तुतस्तु उपास्य प्राप्तिरूप फलविषयः तत्क्रतुन्याय इति कार्यं बादरी।
उपास्य प्राप्ति रूप फल विषय तत्क्रतु न्याय यत्क्रतुर्भवति यथा उपासते तथैव स किं भवति इतः प्रीत्य अपि तथैव भवति अर्थात् लोकान्तरेऽपि यथा अत्र उपास्यते तथैव तदनुरूपम् एव तस्य इतः प्रीत्य तत्क्रतुरेव भवति अत्र उपास्य अहङ्ग्रहवतीषु उपासनासु अहमर्थो जीवो भाविना गतिमत्व सत्यसङ्कल्पत्वादिना उपासनीय इति तद्विषयत्वेनापि तत्क्रतुन्याय उपपद्यते अत्र तत्कृतन्यायः अत्र न सुसङ्गतम् अत्र तत्कृतन्यायः न लगति इति अत्र किं भवति पूर्वपक्षः तत्र उक्तम् अस्य समाधानं तत्र कालवैषम्ये यथा भूतगुणः तथा भूतगुणो अस्य पुत्रो भवति इत्यस्मिन् वाक्ये व्यवहारे पितृगुणानां पुत्रगणानां च पुत्रगुणानां च वर्तमानत्व भविष्यत्व वैषम्यः सा यत्क्रतुर्भवति तत्र इतः अत्र यत्क्रतुर्भवति तथा इतः प्रीत्य भवति एवं तत्र यथा कथा इति साम्य प्रतिपादनं च दृश्यते अहङ्ग्रहवतीषु ब्रह्मोपासनासु अहमर्थो जीवो भाविना अर्चिरादि गतिमत्व सत्यसङ्कल्पत्वादिना उपासनीय इति तद्विषयत्वेनापि तत्कृतन्याय उपपद्यते अत्र ज्ञानी जीवः उपासनासु अहमर्थो जीवः अर्थात् जीवः स्वात्मा भेदेन अभ्युपगमात् ऊर्ध्वमपि उत्क्रान्त्यधिकरणे केषाञ्चिदेत्र उत्क्रान्तिविषये बहूनि मतान्तराणि सन्ति यथा किं वर्तते प्रतिज्ञालिङ्गसिद्धेरिति आश्मरतिः उत्क्रमिष्यत् एवं भावादिति औडुलोमिः येषां मते उत्क्रम्य अंशम् आहत्य उत्क्रमणं भवति तत्र ज्ञानी जीवः इतः प्रेत्य तत्कृतु नाम सय्यः यावदायुः स्वात्माभेदेन येन उपासना विहिता स तस्य उपासना तेनैव तत्कृतुः इति न्यायेन तथैव प्रीत्य अर्थात् मध्यनाड्या स तु ब्रह्मलोकं प्राप्नोति एवं तत्रापि तत्कृतन्यायः सम्यक् सुसङ्गतः यं यथा यथोपासते तथैव भवन्ति इति श्रुतिः अत्र ये उपनिषत्सु अपि वर्तते गौडपादकारिकायाम् अपि वर्तते तं तथा भूत्वा अवति इति गौडपादकारिका और ब्राह्मणारण्यग्रन्थेषु अपि वर्तते शताध्मानीयब्राह्मणे अपि सयं तं यथा यथा उपासते तथैव भवति तथैव तस्य भवति श्रुतिस्तु परमेश्वरं भक्ताः येन प्रकारेण अम्बासहितत्वा अर्धनारीश्वरादिना वस्त्रभूषणादिविशेषेण चोपासते तेभ्यस्तथैव आविर्भवति इति एवं परत्वेन उपपद्यते अत्र श्रुतिस्तु परमेश्वर एतावता यत्तं यथा यथोपासते तथैव भवन्ति इति श्रुतिवाक्यम् एतत् परमेश्वरं भक्ताः येन प्रकारेण अर्थात अम्बासक्तत्व अर्धनारीश्वरत्वादि अर्धाम्बिके शम्बनिशं वपुराश्रयाम् अर्धाम्बिकेशरीत्या भगवत्या वस्त्रभूषणादिविशेषा षष्ठ्युपचारादिभिः यः भगवतीम् उपासते तेभ्यः तथैव आविर्भवति इत्येवं परत्वेन उपपद्यते तथैव कथम् आविर्भवति आभरणानाम् अत्र भवति सुखित दुःखित इत्यादि धर्माणां धर्म्यभेद भावनया भावना भवति आभरणम् अर्थात् सार्वात्म्यात् ये आभरणानि किरीटादिकम् आहत्य किरीट यानि काञ्च आभरणानि भगवती समर्प्यन्ते ते सर्वे धर्म्या अभेद भावनात्मकं
भावनया एतेषां समर्पणं भवति। ये सूक्ष्म अर्थात परापूजा इति प्रसंगे तो एवं तादृगाकारश्चिन्तामणिरेव ईश्वरः तादृश योगेन यजन्ते साधकाः स्वयं निद्रे अर्धनाशादिविधौ यद् वस्त्रभूषणादिकं यत्किमपि दीपेत् प्रदीयते समर्प्यते तद्देव्याः पुनः साधकाय दीयते इति न तत्तु अतीव तद्भवति किं कृपणाफलहितवः यादृशाकारयोगेन यजन्ते साधकाः भासते तादृगाकारश्चिन्तामणिरिव ईश्वरः ये यदा मां प्रपद्यन्ते तांस तथैव भजामि। ये भक्तस्य भावानुरूपेणैव तत्र भवति ईश्वरानुग्रहः तादृगाकारश्चिन्तामणि यद्यद् धिया तौरुगाय विभावयन्ति तत्तद्वपु प्रणयसे सदनुग्रह अनुग्रहाय तादृगाकारश्चिन्तामणिरेव ईश्वर इति शिवागमे श्रूयते। अत्र शिवागमे तु कृत्रिमम् अपि उपचारः अकृत्रिमफलाय भवति शिवस्य। यदा यदि कस्मैचित् जनं पुरतः उपावेश्य भो तुभ्यं शाकानां मयुतं दास्यामि और रत्नसिंहासने उपावेशयामि चंदनादिकं विलेपयामि और सुरभिगन्धावरणं समर्पयामि और दीयते किमपि न स तु वराकः कुपितः यष्टिकया प्रहरिष्यति। किन्तु भक्तेन उक्तम् अकृत्रिमापि शिवे भक्तिः अकृत्रिमापि शिवे भक्तिः अकृत्रिमफलप्रदा सा चाकृत्रिमा चेत् किं फलम् इति उच्यताम्। कस्य वर्तते ये मन्ये ये जगद्धरभट्टस्य वर्तते उत्पलदेवाचार्यस्य वा वर्तते। कृत्रिमापि शिवे भक्तिः अकृत्रिमफलप्रदा तो चिंतामणिरिव तादृगाकारश्चिन्ता यादृशाकारयोगेन यजन्ते साधकाः स्वयं भजन्ते भासते तादृगाकार चिन्तामणिरिवेश्वरः। चिन्तामणिः तत्र चिन्तामणये यत्किमपि समर्प्यते अक्षतादीनि तच्चिन्तामणि प्रीति प्रेष्यति तत्तु चिन्तामणित्वमेव अस्य नास्ति। चिन्तामणिः यत्किमपि मनसि चिन्त्यते तत्सर्वं सम्पाद्यते चिन्तामणिना। एवमेव शिवे अकृत्रिमा विभक्तिः स्यात् चेत् सा च अकृत्रिमफलप्रदायिनी भवति। ऊह्यते कविना सा चेत् अकृत्रिमा यदि भक्तिः स्यात् तो तस् किं फला इति उच्यते। कर्मकर्तृभावनिर्देशः छान्दोग्ये एषम आत्मान्तर हृदय इति वाजसने यज्ञे एवं अयमन्तरात्मन् पुरुषो हिरण्मय इति तयोः असमानविभक्तिनिर्देशश्च ब्रह्मणि उपास्य एव उपपद्यते। तदेव पठ्यताम्। तस्मात् बहु आञ्जस्यानुरोधेन आकाङ्क्षितस्य अपि अर्थप्राप्तस्य उपासकस्य अनुवादकं स इति पदम् अङ्गीकरणीयम्। स यत्क्रतुर्भवति स यदानीं यत्क्रतुर्भवति जीवन्नेव स प्रीत्य तथैव प्रीत्याभि संभविता तथैव प्रीत्यापि भवति इति सकारेण अस्मिन् उपनिषद्वाक्ये स इति पदम् इति अङ्गीकरणीयम् इति भावः। बहु आञ्जस्यानुरोधेन तत्र सखायः तत्र कश्चित् चैत्रः मृतः मैत्रः जातः चैत्रेण जीवति इह अत्र यत् भावितं यत् क्रतुः चैत्रः आसीत् स मैत्ररूपेण उत्पन्नः मैत्रः अपि तत् क्रतुर्भविष्यति इति अत्र नास्ति। अत्र समानादिकरण्य अनेन आञ्जस्य अनुरोधः अपि वर्तते और आकाङ्क्षितस्य अपि अर्थप्राप्तस्य उपासकस्य अनुवादकं भवति स इति पदं। स यत् क्रतुर्भवति तत्र
स एव इति एवकारेण अन्येषां व्यावर्तनं क्रियते चेत् तथेतः प्रेत्य भवति स एव तथा तथा इतः प्रेत्य भवति इति अर्थः अस्य स्पष्टतरः जायते। यद्वा एतमितः प्रीत्या विसम्भवितास्मीति इति अनन्तरं यस्य स्यादत्थानविचिकित्सास्ति इति श्रूयते तस्य अयम् अर्थः। अविसम्भवितास्मि इत्यनेन यः प्रकारः उक्तः अयं प्रकारो यस्यार्थः सत्यो निश्चितः स्यात्। अद्धा निपातः भवति। रामस्वयं अद्धा ये निपातः भवति। अद्धा मूर्धनि तत्र नायात्। आयाति स्वामिचरण। अद्धा इति कश्चित् निपातः भवति। यदि निपातः अनर्थको निपातः सार्थको निपातः वा रामस्वयं सन्ति। एक मिनट जी जी संपदा प्रमंते संपदा अद्धा आदित्य निपात पदम संपदा निपातः अर्थात् नहीं सार्थकः अनर्थकः हो। नहीं निपाता संपदा सार्थकः तो सार्थकः है व्यंजकत्वात् संपदा अत अधिकारार्थम अत आरंभ मंगलार्थम अनेके अर्थानेन अभिव्यज्यन्ते अतः एतेषां सार्थकत्वमेव संपदा। न तु विचिकित्सा संशयो अस्ति इति अत्र यत् शब्दस्य प्रतिनिर्देशसापेक्षत्वात् तत्प्रतिनिर्देशार्थः सक्रतुं कुर्वीत इति अत्र तत् शब्दः। तस्मात् सक्रतुं कुर्वीत। प्रथमे स यत् क्रतुर्भवति तथेतः प्रीत्य द्वितीयो अंशः। तृतीये अंशे तस्मात् सक्रतुं कुर्वीत। अत्र तत् शब्दः यत् शब्दः कस्मिन् अर्धे गृहीतः सुसमञ्जस आञ्जस्यम् आञ्जस्याय भवन्ति इति तावता प्रतिपादितम्। एवं मनोमयत्वादि उपास्य यत्तदो नित्य संबंधः यत्तदो नित्य संबंधः यत्परेण यत् प्रतिपाद्यते तस्यैव परामर्शात् तत्पदेन व्याकरणरीत्या अपि अस्माकम् एव पक्षः समर्थ्यते। जी सांसद येन यस्य परामर्शः तदनन्तरं परिकृष्टपदस्यापि तस्यैव परामर्शः यत्तदो नित्य संबंधः तस्य नियमः यत्तदो नित्यसम्बन्धात्। जी सर अभिसंभावितास्मि इत्यनेन यः प्रकारः उक्तः अयं प्रकारो स्यात् अद्धा सत्यो निश्चितस्य न च विचिकित्सा संशयोऽस्ति इति तत्र अत्र यद् शब्दस्य प्रतिनिर्देशसापेक्षत्वात् तत्प्रतिनिर्देशार्थः सक्रतुं कुर्वीत इति अत्र तत् शब्दः। एवं मनोमयत्वादि उपास्य गुणजात तदुपासनाकर्मो उपास्य प्राप्ति फलरूपेषु यथा संशय लेशोऽस्ति न प्रचरति तथा श्रवणमननाभ्यां निश्चित्युपासनाम् आरभेत इत्येवं सक्रतुम् इत्यादेर्न विचिकित्सास्ति इति अन्तस्य अर्थः पर्यवस्यति। शिवार्गमणिदीपिकाकारेण अपि भामधीकारवत् तत्र सकृत्श्रवणेन ज्ञानम् इति न स्वीकृतम्। त्रैवागमिकादिषु इव श्रवणमनन निधिध्यासन साक्षात्कारः तदनन्तरं भवति ज्ञानम्। अन्यथा तन्निश्चयस्य उपासनापेक्षित्वा योगात् सूत्रे विवक्षितविशेषणेन तत्कृतन्यायविरोधात् ब्रह्मसाधारणगुणान् अविवक्षिता इति शङ्का निराकृता। ब्रह्मणि उपपत्त्या च जीवे अनुपपत्तिर्विवक्षिता तया बहुवाञ्जस्यानुरोधात् स इत्येतस्य अनुवादकत्वम् अग्रिम तत्शब्दप्रतिनिधिक्षकं वा कल्पयितुं युक्तम् इति सूचितम्। अत्र सत्यसङ्कल्पादि विवक्षितगुणोपपत्तेश्च इत्यत्र विवक्षितगुणानां सत्यसङ्कल्पत्व सत्यकामत्व इत्यादीनाम् एव विवक्षितगुणत्वेन तत्र ग्रहणं भवति।
स्वरप्रतीतानां नित्याविर्भूतसत्यसङ्कल्पत्वादीनां जगत्सृष्टित्वादि आक्षिप्ततया श्रुत्यन्तरप्रसिद्धा च ब्रह्मलिङ्गत्वेन स्पष्टानामपि पूर्वपक्षदशायां दशायाम् उपास्य ब्रह्मगुणत्वासम्भवशङ्का कलुषितत्वात् ब्रह्मलिङ्गत्वेन स्पष्टलिङ्गत्वे स्पष्टलिङ्गावभासे सति अपि पूर्वपक्षदशायां पूर्वपक्षेण यः उपास्य ब्रह्मणः गुणत्व तत्र उपास्य ब्रह्मणि तादृश सत्यकामत्वादि गुणानाम् असम्भवत्वया शङ्का उत्थापिता तया शङ्कया कलुषितत्वात् अनतिस्पष्टता इति पादसङ्गतिः सर्वत्र प्रसिद्धाधिकरणम् इदानीम् अनुपपत्त्यधिकरणं श्वः भविष्यति। यः सामान्येन जीवस्य उपास्यत्वं नास्ति किन्तु उपासकत्वम् इति निरूपितम्। उपास्यत्वं नास्ति किन्तु उपासकत्वं वर्तते। पुनरपि जीवे तत्र नादेवो देवमर्चेत् द्रो भूत्वा ये देवम् इत्यादि रीत्या तत्र जीवशिव और परमशिव इति कल्पनीयम्। और पाशुपतानां माहेश्वराणां महामहेश्वराणां पक्षे तु शिव विष्णुर्भूत्वा यजेत् शिवम्, शिवः भूत्वा यजेत् विष्णुं, विष्णुर्भूत्वा यजेत् शिवं, शिवस्य हृदये विष्णुर्विष्णोस्तु हृदये शिवः। तत्र ब्रह्मणः जीवस्य उपास्यत्वम् और अस्य उपासकत्वे बाधा न आयाति। और नारायणस्यापि केचित्सु सूत्रेषु साध्यनारायणः भवति ऋषिः, सिद्धनारायणः भवति देवता। तो एवम् एकस्मिन्नेव उपासकोपास्यत्व भेदं परिकल्प्य तत्र उपासनादीना दिषु प्रवृत्तिर्भवति। नारायणस्यापि विश्वादिक ब्रह्मविषयकम् उपास्यत्वं नोपास्यत्वम् इत्यविधातुम् इदमधिकरणम् आरभ्यते। नारायणस्यापि सकल जीव समष्टि रूप हिरण्यगर्भोपादानभूतस्य नारायणः आपो जीवः नारायण इति शब्दस्य 11 विधा अर्थः कृतः शास्त्रेषु। तत्र नारायणः नराणां जीवानाम् अयनं समूहः इति नारायणः। सकल जीवानां समष्टिरूप हिरण्यगर्भः, हिरण्यगर्भो सकल जीव समष्टिरूप जीवानां जीवाभासानां चिदाभासानां यह एक जीववाद प्रक्रियायाम् एक मुख्य जीवः हिरण्यगर्भ एव भवति। तस्यापि उपादानभूतस्य कार्यब्रह्मणः अपि उपादानभूतः कारणब्रह्मरूपनारायणस्यापि विश्वाधिकब्रह्मविषयकम् उपासकत्वं नारायणस्यापि उपासकत्वम् एव अत्र वर्तते। दिव्यापक्षे तु वर्तते एतामेव पुराराध्य एकः श्लोकः वर्तते। एतामेव पुराराध्य विद्यां त्रिपुरो भैरवीं त्रैलोक्यमोहनं रूपमकार्षीत् भगवान् हरिः। तत्र हरिविद्या विष्णोः अपि अनुलोम विलोमेन कादिपञ्चाक्षरी विद्यायाः विष्णु उपासिता नारायणोपासिता एका विद्या वर्तते। तत्र आदौ प्रथमकूटं, द्वितीयकूटं, तृतीयकूटं, तदनन्तरं तृतीयकूटं, मध्यमकूटं और वाग्भवकूटम् एवं क्रमेण या श्रीविद्या निष्पद्यते तद्भवति नारायणेन उपास्या। तो अतएव नारायणस्यापि उपासकत्वम् एव तावद्भवति। उपास्यत्वं कस्य स्यात् अग्रिमे सूत्रे ज्ञास्यामः। किञ्चित् समयः वर्तते। अनुपपत्तेस्तु न शारीरः। यः किमासीत् श्रद्धमण्डलम् यानि तत्र भुवनानि चण्डिके तत्र कृष्णमपि गीयते स्थितौ। तत्र नाम कालाग्निरुद्रम् आरभ्य नाशितशु पर्यन्तं यानि भुवनानि सन्ति, कति सन्ति 20-30 भुवनानि सन्ति। तानि कृष्णमपि गृह्यते स्थितौ। स्थितिकार्ये सम्पूर्णं षडर्थप्रपञ्चं स्वस्मिन् निगृहीत भवत्यां निगृहीतं वर्तते। कृष्णमपि गृह्यते
स्थितौ अत्र चण्डिके इत्यस्य अर्थः दुष्टदमनशीलत्वम्। अस्माकं पक्षे तु चण्डी नाम श्लोकः किम् आसीत् शिवमणिजी? ये चण्डी चण्ड गुरुकिलो कल्मष सिन्धु मग्नाः। पूर्वतरे श्लोके अणून् अणून् आणवं मलम् उज्झति इति प्रोक्तम्। आणवं मलम् एव चण्डकी। ये देवी दुरधरकृतान्तमुखान्तरस्था ये कालिकालग पाषणितान्तबद्धा ये चण्डि चण्ड गुरुकलम किल्विष सिन्धुमग्ना तान् पासि मोचयसि ताडयसि स्मृतयो तारयसि स्मृतयो। इदानीं वाच्यवाचकभेदेन प्रशस्तस्य षडत्वना षडध्वा भवति विमर्शार्थः प्रकाशार्थः प्रकाशार्थः भवति वाच्यः विमर्शार्थः भवति वाचकः। तो येषां षडध्वरूपं प्रकाशयितुं तद्ज्ञानेन अस्य ज्ञानस्य किं फलं? प्रकाशाद्व विमर्शाद्व वाच्यवाचकभेदस्य परिज्ञानस्य किं फलं? शास्त्रीयपदार्थसंस्थापयितुं चोपक्रमे तद्ज्ञानेन विनेयजनेषु विनेयाः भवन्ति ये विनयमुपदेशं प्राप्तवन्तः। शिवकथायां विनेयानाम् अधिकारः भवति, उद्धतानां नहि, स्तब्धानां नहि। ये भवन्ति स्तब्धीमानमदान्विताः तेषाम् अत्र अधिकारः नास्ति। अत एव पराहन्तास्वरूपस्य स्वरूपे शिवे यः क्षुद्राहङ्कारम् आदाय शून्यप्रमातृत्वम् अपरप्रमाम् आदाय तत्र कश्चित् कस्यचित् अपि अहमहमिका तत्र न भवति। अहमर्थरूपे रूपे परमात्मनि परमात्मानं कः नाम अतिशेरते परमात्मानं। इदानीं विनेयजनेषु शास्त्रीयपदार्थं संस्थापयितुं चोपक्रमते वर्णमन्त्रपदजृम्भया समा वर्णमन्त्रपदजृम्भया सम याः कला तदनु तत्त्वमण्डलम् या कलास्तदनुतत्त्वमण्डलम् यानि तत्र भुवनानि चण्डिके यानि तत्र भुवनानि चण्डिके तानि तत्र कृष्णमपि गृह्यते स्थितौ। तत्र कृष्णमपि गृह्यते स्थितौ। इदानीं सम्पूर्णं षडध्वमण्डलं शक्तिस्वरूपे स्वाभिन्नतया अवस्थितं श्रीकाले च बहिःसृष्टौ समुपलभ्यत इत्युक्तं पूर्वस्मिन् पद्ये। तत्र सृष्टिकालो बहिः सृष्टौ अत्र बहिः किं भवति? मुकुरनगरवत् स्वस्मिन्नेव यथा मुकुरे दर्पणे प्रतिबिम्बिता नगरः दर्पणात् बहिः न दृश्यते। एवमेव मुकुरदर्पणाभ्यन्तरगतं यत्किमपि प्रपञ्चजातं विश्वजातं तत्सर्वं तस्मिन्नेव अन्तर्भूतं। तत्र बहिरिव उक्तम् अस्माकम् आचार्यैः। बहिरिवोद्भूतं यथा नित्य इवकारेण न तु वस्तुतः बहिः, यतो हि तत्र बाह्याभ्यन्तरभेदः तत्र न सम्भवति। अत एव इवकारेण निर्वाहः। इदानीं शक्तिसम्बन्ध अद्वयविमर्शेण समुपास्यते। यत्र ईषद्भेदभावः किञ्चित् बहिर्मुखतया तत्र किं भवति? ससुक्षोन्मेषः भवति, तत्र भवति किञ्चित् भेदाग्रह। बहिःसृष्टौ यत् उपलभ्यते तत् बहिर्मुख परामर्श प्रतिद्वन्द्वित्वेन तस्य प्रतिबन्धितया स्वस्मिन् अवस्थितं। यथा योगिनः जनैः कवलं भुक्त्वा स्वशरीरे स्थाप्यते, एवं ये नटनानन्दनाथः लिखति योगिभिः षड्त्रिंशत् तत्त्वात्मकं प्रपञ्चं स्वाभ्यन्तरे कवलीक्रियते। अलङ्ग्रासः हठपाक इति रीत्या अलङ्ग्रासः भवति, तत्र निगिलनं क्रियते। चर्वणानन्तरं निगदिता भोजनादिप्रक्रियायां तत्र चमु भक्षणार्थं धातुः, चमु अदनार्थं धातुः, चमत्कारः आत्मविश्रान्तिः आनन्दः तत्सर्वम् आस्वादनेन भोजनादिक्रियायां यदा लवणतिक्तकर्कषायादीनां रसानाम् आस्वादनं भवति, एवमेव तादृशैः अपि स्वात्मविमर्शस्य अतीव परमानन्द
परमानन्दास्पदत्वात् तस्य परमानन्दात्मकत्वात् एवमेव तत्र सादृश्यं सादृश्येन निरूप्यते आगमशास्त्रे। शक्तिसम्बन्ध अद्वयविमर्शेन समुपासिता शक्तियोगी जनैः निरन्तरं स्वात्मा भिन्नतया भाव्यते। एकस्मिन् ध्याने भगवत्या ध्यानं वर्तते सदा परमेश्वराकार ध्यानस्तिमितुल्लोच ईषत् बहिर्मुख प्रसरः सदाशिवादि दशासु यद्वा ईश्वरः भवति बहिरुन्मेषः निमेषोऽन्तः सदाशिवः शक्तिः भवति शिवेन अविनाभावा किन्तु तत्र किञ्चित् तत्र शिरक्षादिनिमेषः तत्र उपलभ्यते। अन्यथा तु शक्तिः स्वात्मभिन्नतया भाव्यते। अत्र उक्तं योगिनः शाक्ता वा शैवा वा उभयात्मका वा तत्र योगिनां स्वात्माभेदेनैव परामर्शः भवति। विमर्श अपरपर्याय इच्छाशक्तिर्महात्म्यावभासनं कुर्वं शक्तिभे वैभवं भङ्गिवेदेन वर्णयितुं प्रस्तौति। त्वं निरावरणयुक्तिमा स्थितैः त्वं निरावरणयुक्तिमास्थितैः तावकाद्वयविमर्शसाधिता तावकाद्वयविमर्शसाधिता अन्तराहितषडध्वमण्डपैः अन्तराहितषडद्वमण्डपैः योगिभिर्जननिशश्वदीक्यसे। योगिभिर्जननि शश्वदीड्यसे। एकः सङ्ग्रहश्लोकः वर्तते रामचन्द्रमहाभागा एवम् आचार्य। ये कर्मठानां ये क्वः हरिः केन हरिः कीदृशः आराध्यते कर्मिणां स्थण्डिले हरि एव तापसानां हरिः सूर्ये कर्मिणां स्थण्डिले हरिः योगिनां हृदये प्रोक्तं सर्वत्र ब्रह्मदर्शिनः। सत्यमाचार्य सत्यं। योगिभिः स्वहृदये अन्तराहितषडत्वमण्डपे षडत्वमण्डपे योगिभिः शश्वत् सदैव अनवच्छिन्न तैलधारावत् चित्तप्रवाह रूपेण विमर्शात्मिका भगवती शिवा अविनाभाव भाजां भगवती योगिनः अमुपास अंतरा इत ये शद तत् पुरश्चरण ये किं पूर्णाभिषेक पद्धत्यां लिखितं। तदनन्तरं षट्त्रिंशत्तत्त्वात्मके महायोगपीठे षट्त्रिंशत्तत्त्वात्मके महायोगपीठे संस्थितां निज इष्टदेवतां चिन्तयेत। तत्र बाह्य मंडल मूर्ति विग्रह और यंत्रादीनां कश्चिदपि प्रयोजनं नास्ति। स्वाभ्यन्तरे षडध्वानां एकस्य प्रक्रियापि कथंचित् सूत्रे वर्तते। जगत्काये कृत्वा तमपि तदपि हृदये तच्च पुरुषे पुवांसं बिन्दुस्थम्। एवं जगतः बिन्दु जगत नाम षडध्व प्रपंचम बिन्दौ समावेश्य काचित्सु पद्धतिषु षडत्वं भ्रूमध्ये विचिन्त्यते। षडध्वदेवतानां भ्रूमध्ये न्यासः क्रियते। निरावरण युक्तिमास्थिते। निरावरणं नाम तत्र आवरणं तस्य अनावृत रूपत्वात् न निरोधोऽस्ति कश्चित् केनापि अप्रतिहतत्वात् निरावरणम् अनन्ताकारः यस्य कश्चित् अवच्छेदकं परिच्छेदकं यस्य नास्ति तद्भवति निरावरणं। युक्तिमास्थितैः तावकाद्वय विमर्श साधिता। सा युक्तिः अद्वय विमर्शेन या युक्तिः या साधिता विमर्शेन अद्वय विमर्शेन षडध्वमण्डपाभ्यन्तरे या भगवत्याः अंतराहित अभ्यन्तरे तत्र हृदयकमले वा सहस्रारे वा अभ्यन्तरे नाम अंतरमुक्तया स्वस्मिन्नेव आहित षडध्वमण्डपे षडध्वरूपमण्डपे योगिभिः यद् यदि षडध्वमण्डपं तर्हि भगवती अंजसैव तत्र मण्डपात् तत्र षडध्वातीता भविष्यति। षडध्वातीतो भवेत् शिव। अध्वातीत शिवेन
अविनाभावभूता भगवती योगिभिः हे जननी त्वं शश्वदीड्यसे। अन्येषां तो आवाहन स्थापन अवगुंठन और किं भवति सम्मुखीकरण इत्यादि द्वारा और उपचारे संपूज्य तदनन्तरं विसर्जनं भवति। योगिभिः स्वाभ्यन्तरात् प्रवहन्नाडी पुटात् भगवतीं चित्शक्तिरूपिणीं भगवतीम् आवाह्य पुष्पादौ पुष्पांजलि गृहीते त्रिगंडा पुष्प गृहीते त्रिगंडा मुद्रया आवाह्य यंत्र विग्रहादौ भगवतीम् आवाह्य अर्चनादिकं विधाय तदनन्तरं तस्मिन् आत्मसात् क्रियते। किन्तु योगिभिः ते बाह्यार्चनासु ये बाह्यार्चनां न इच्छन्ति तादृशेभ्यः योगिभिः शश्वदीड्यसे। अर्थात सार्वात्म्यं भगवत्या सार्वात्म्यं भावयन् एव एवं ईड्यसे भगवत्याः सपर्यां कुर्वन्। विश्वाहंकृति पुष्पे या पूजा सा पूजा पता न पूजा करपादादि मुखपादादि ध्यानं अस्य निवर्तते कस्य सोपज्ञ परिमल्टिकायां पूजनं न विश्वाहंकृति पूजया पूजा सा पूजा मत। हे जननी जनयति स्वस्वातंत्र्येण प्राणिनां विभासुर कर्म प्रक्षालन धिया जनित्वा उदुपाद्य च स्वामी स्व अभिलषित कर्मणि नियुज्य तद्धिताय प्रेरयति तत्संबोधने। त्वं स्वीयाद्वैत भावनया स्वात्मोनुगम दृढ़ीभूता युगपन निराकृतिरपि विश्वाकृतिः अनुक्षणमद्वैत भाव भावितत्वात्। आवरणं लोक व्यवहारे भोजनाच्छादनादो महत् उपकारकम्। आवरणं भोजनाच्छादनो लोक व्यवहारे आवरणं नाम भगवत्याः तत्र संकुचितत्वं भोजनाच्छादन इत्यादि। किन्तु ज्ञानार्जन उपासनादिविधौ निरावृतस्य प्राशस्य तच्च युक्त्या एव निरावृत चैतन्य भावनादार्ढ्येन स्थिरीकर्तुं पार्यते। निरावृत चैतन्य भावनादार्ढ्येनैव ज्ञानोपार्जन उपासनादिषु निरावृतत्वं लोक व्यवहारे तत्र लोक व्यवहार संपादने भाष्ये तैत्तिरीय उपनिषद भाष्ये यदि जीवन मुक्ति सुखे ज्ञानोत्पत्तौ ऐहिकं किमपि भोजनाच्छादनादि वैकल्यं यदि अनुभूयते बुभुत्सुभि जिज्ञासुभि तत्कृते पृथक् किमपि न अनुष्ठेयं किन्तु ब्रह्मविद्यात्मिकाया भगवत्याः एव आराधनाया तत्सर्वं सम्पादनीयम्। तत् यावत् तस्य सम्पादनं भवति प्रज्ञामान्द्यं वा स्यात् भोजनाच्छादनादि वैकल्यं वा स्यात् धनजनादि कश्चित् येषाम् अभावेन यदि जीवन्मुक्तिसुखे बाधा आयाति तो तत्सर्वं भगवत्या उपासनया एव सम्पादनीयं। तत्कृते पृथक् किमपि भवति यज्ञादादिकं न करणीयम्। ज्ञानार्जन उपासनादिविधौ निरावृतस्य प्राशस्त्यं तच्च युक्त्या एव निरावृत चैतन्य भावनादार्ढ्येन स्थिरीकर्तुं पायते। क्रोध लोभ मोहमदमात्सर्यादि चित्तक्षोभक हेतूनां निग्रहम् अकृत्वा युक्तयुञ्जानादि चित्तदशा नाधिगन्तुं शक्यते। क्रोध लोभ मोह महवा तत्र उक्तं पीठेश्वर्या महाघोरा मोहयन्ति मुहुर्मुहुः। क्रोधस्य भवति का खलु वैष्णवी देवी, लोभस्य कौमारी भवति, मोहस्य भवति वैष्णवी मद इत्यस्य वाराही देवी, मात्सर्यस्य ऐन्द्राणी देवी। तो तद्वद पाप पुण्यात्मका कामः भवति ब्रह्माणि ब्राह्मी। तो आभिः चित्तक्षोभक हेतूनां निग्रहम् अकृत्वा येषां निग्रहः तत्र किमपि तत्र दन्तां दन्तैः विचूर्ण्य च किञ्चित् पौरुषयत्नेन तन्न भवितुमर्हति। यथा कण्टकं कण्टकेनैव कण्टकम् औषधं विषमौषधम् एवं भगवत्याः ब्राह्म्यादिरूपेण पशुभावं प्राप्तस्य यत् कामक्रोधादिभिः यत् बन्धनहेतुत्वं भवति तत्र प्रकृत्यादाः भूमिकासु
तमेव शक्तिपादानुग्रहेण पतिभावं प्राप्य सा एव कामक्रोधादीनां दिव्याः किं भवन्ति शक्तयः भवन्ति। तो आसां निग्रहः पशुभावेन भवति। तैकैकं कृत्वा तु तस्य वार्ता एव तत्र न भवति। व्यावहारिकं किमपि युक्तयुञ्जानादि चित्तदशा नाधिगन्तुं शक्यते। द्वन्द्वक्षोभातीता हि बुद्धिर्योगकर्मणि प्रभवति। भोगैश्वर्य प्रसक्ता सा आञ्जस्येन योगपथात् अपहर्तुं शक्यत इति सतत निरावृत चैतन्य ध्यानं प्रवणतया योगिनाम् अपेक्षिता। योगिभिः तत्रोक्तं प्रतिबधनात्यभीकान् स्वपाशेन अभीकान् अर्थात् ये सच्चन्दनवनितादिषु एव प्रसक्ताः तान् वैरमुखतया संसारे न निक्षिपति। और तद्विपरीतेन ये समाधि यद्वा अनुग्रहीताः गुरुणा उपकृताः भक्तिभाव शवलिताः ये सन्ति तेषां पाशजालान् निःकृत्य भगवती तान् आभिमुख्येन स्वात्माभेदेन प्रत्यभिज्ञापयति। स्वस्वरूपं प्रत्यभिज्ञापयति। अतो युक्त्या योगिभिः निरावृत चैतन्यम् आसादनीयं न तु सावरणं चैतन्यम् अर्थात् योगिभिः ऐहिकाय भोगाय न यतितव्यम्। षडग्धरूपं मण्डपमिव मण्डपम् आश्रयस्थानं यैः तैः। क्वचित् महायोगपीठस्य कल्पनायां षट्त्रिंशत् तत्त्वात्मकं महायोगपीठः भवति। षट्त्रिंशत् तत्त्वे षट्त्रिंशत् तत्त्वानां पञ्चमहाभूतानां कलानां निवृत्ति प्रतिष्ठा विद्या शांति शांत्यातीत कलानां कलासु अपि द्विशताधिकभुवनानाम् अवस्थितिः मन्यते। तो एवं ईदृशं सम्पूर्णं विश्वप्रपञ्चं देव्याः आसनत्वेन विभाव्य तदनन्तरं ये भवति योगपीठः। तो तत्र तस्मिन् पीठे भगवतीम् उपावेश्य चित्शक्तिरूपिणी सुषुम्नारूपिणी चित्शक्त्यात्मिका किं भवति विवेकवृत्त्यवच्छिन्न चैतन्यात्मिकां भगवतीं तत्र उपावेश्य तस्याः सततम् उपासनाम् अर्थात् विमर्शं तत्र विमर्श नैरन्तर्येण प्रत्यवमर्श दार्ढ्येन योगिनः उपासनां कुर्वन्ति। नीतिनिपुणैः सेवा धर्मः परमगहनो योगिनामप्यगम्यः। ये सेवा धर्मः मन्यत्र व्याख्यात्रिणां सपर्या मर्यादा तरलकरणानाम् असुलभः। बाह्यार्चनादौ कर्पादादि प्रक्षेप मंत्रोच्चारणे तो यः कः कर्तुं न शक्नोति। अभ्यन्तरे चित्तवृत्ति एकाग्रवृत्ताकः सन् यः भगवत्याम् आराधिषति तत् यस्य कस्यापि वशे तद् यः कश्चिदपि कर्तुं न शक्नोति। तत्तु केचन विरला एव ये भगवत्या उपकृताः तेभ्यः एव स्वाभ्यन्तरे महायोगपीठे शिरसा महायोगपीठे स्थितं गुरुं तदभेदभावा तदभेदभागिनीं भगवतीं ते स्वात्माभेदेन अभ्युपगम्य गच्छन्ति। पुरा प्रोक्तं तत्र स्वयं भगवत्याः रूपं समासाद्य देवी रूपं स्वात्मानं भावयित्वा सा च देवी हृदयतः सा च देवी परमेश्वरेण अभेदभावापन्ना अतएव स च साधक अंजसैव शिवात्मैक्यं प्राप्नोति। इदानीं मूलाधारात् द्वादशान्तं यावत् प्रसृतं जगत् स्वस्वरूपे संस्थाप्य सर्वमपि प्राणिसमूह स्वीयचिदानन्दात्मनि धावनी नीत्वा और सुखिनं कुरु कुरु इति साधक प्रार्थनां समाजन शिवां स्तौति। पतंजलिना महर्षिणा आसन्न संवेगानां तीव्र संवेगानाम् आसन्ना इति लिखितं। तो अत्र तीव्र संवेगः भगवत्या उपकृतानां भगवत्या अनुग्रहेण संवेगस्य तीव्रता जायते तेन आसन्नः तत्र यम नियमादि आसन प्राणायाम यंत्रणा त्रोगनं भवति। एषां यंत्रणया तत्र इममेव सिद्ध्यति यत् योगफलं तत् स्वयमेव भगवत्या अंजसैव वितरीतुं शक्यते।
मूलतः प्रवृत्तिपावकाश्रयम् ततः प्रवृत्तिपावकाश्रयम् द्वादशान्तनिधनं शिवे जगत् द्वादशान्तनिधनं शिवे जगत् माहतत् प्रतनयोर्निषेदुषी वाह तत्पथनयोर्निषेदुषि मज्जयस्व तव धाम निचितपदे मज्जयस्व तव धाम निजितपदे मज्जयस्व स्वयं तव चित्पदे धाम्नि वामज्जयस्व इति भक्तः यथा कश्चित् अर्वकः शिशुः मातरं प्रार्थयति अहं स्वपादचारेण मया अटितुं न शक्यते त्वं मामुत्सङ्गी उत्थाप्येता तत्प्रणय एवं प्रार्थनाया भक्तिदार्ढ्येन अपि भगवती उपकुरुते तो शास्त्रेषु यद्लिखितं प्रतिविज्ञानदये किम् आद्यन्तकोटिनिभाननम् उपायः आत्मभेदेन प्रयोगमस्ति उपायः यस्य विश्वम् आत्मसात् करोति बललाभे विश्वम् आत्मसात् करोति तत्र विश्वस्य आत्म उपरि तृतीये 80तमे श्लोके बललाभे विश्वम् आत्मसात् करोति अर्थात स्वाश्रये स्थितौ श्रद्धप्रपञ्चं स्वस्मिन् स्थापितं स्वस्मिन् अंतर्भूतम् इति योगिनां भाव्यते द्वितीये श्रद्धप्रपञ्च प्रकाश विमर्शात् वाच्यवाचक भेदेन भगवत्याः सार्वत्म्यं विमृश्यते अस्मिन् प्रार्थ्यते कि मूलाधारम् आरभ्य अर्थात तस्य मूल नाभि मूल कंद नाभि हृदय कंठ तालु और ललाट भ्रूमध्य ललाट ब्रह्मरंध्र द्वादशांत और द्वादशांत निधनम शिवे जगत द्वादशांते नरकेशांचितमते सप्तदशांते भैरव बिले जगत प्रविलीयते तो तत्र वाह भवति वाहच्छेदः आद्यन्तकोटि निभालन और विकल्प क्षयः इत्यादय इह उपायाः तत्र प्रतिविज्ञानदे यत् हितं तत्र प्रथनयोः निषेधुषी तत्र या निषेधुषी तत्र या भगवती शिवेन अविनाभूताया तिष्ठति तत्र तस्मिन् चित्पदे धावनी मां तव चित्पदे धावनी मां मज्जयस्व मां तत्र स्वयं चक्रात् चक्रं दलात् दलं स्वयं मां तत्र नीयता यदि हठयोगेन क्रियते तत्र कदाचित् वैषम्येन प्राणः जीवः वा कस्मिंश्चित् नाडी अस्मिन् नाड्यां यदि प्रविशेत् चेत् तत्र साधकस्य उन्मादादयः अपि भवितुं शक्नोति रोगे व्याधयः जन्यन् भविष्यन्ति अत एव भक्तिभावम् अवलम्ब्य भगवती कुण्डलिनी एव चित्शक्तिरूपेण क्रमात् क्रमं ये मेरुदण्डस्य अभ्यन्तरे सर्वेषु दलेषु भगवती एकैकं कृत्वा जीवम् उपरि नयति और द्वादशान्ते सप्तदशान्ते तत्र शिवेन ऐक्यं प्रापयति इति अत्र कालिदासेन महाकविना भगवती प्रार्थ्यते ओम नमो अहं पदार्थाय लोकानां सिद्धेतवे सच्चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने आनंद घन स्वात्मा परमार्थावभासिने